meaning. These are the meanings of lesson 1. You have to write and learn. And now exercise 1. अधोलिखितेभ्य विकल्पेभ्य समुचितम उत्तरम चिनुत। Choose the correct answer. पूर्वे के सम जनानः भागम उपासते। मनुष्यः, असुरः, देवः, सर्वे। Answer is देवः। कवि ही किम याचते? भद्रम, दुरितम, सुखम, धनम। Answer is भद्रम। जाया कीदृशीं वाचं वदतु? ललिताम, शांतिवाम, ज्ञानयुताम, शोभनाम। Answer is शांतिवाम। सर्वे कीदृशः भवन्तु? योगिनः, मानिनः, सुखिनः, बलिनः। Answer is सुखिनः। पर्जन्यः कदा वर्षतु? ह्यः, अद्य, श्वः, काले। Answer is काले। हे देव, दुरितानि पराशु, अग्नि, वरुण, सवितर, वायु। Answer is सवित। पुत्रः अनुवृतः भवतु, मित्रस्य, मातुः, पितुः, स्वसुः। Answer is पितुः। निरामयः भवन्तु, पक्षिणः, जन्तवः, सर्वे, पशवः। Answer is सर्वे। सर्वे पश्यन्तु, दुरितानि, फलानि, धनानि, भद्राणि। सर्वे भद्राणि पश्यन्तु। पृथ्वी भवतु, बलशालिनी, सस्यशालिनी, जलपूर्णा, धनपूर्णा। आंसर इज सस्यशालिनी।